સૌ પ્રથમ ભગવાન આપણે ગણપતિ ગજાનનજી મહારાજને નમસ્કાર કરી દેવાના। ઓમ શ્રી મનમાં ગણાધિપતયે નમો નમઃ। આપણા જે ઈષ્ટદેવ હોય ઈષ્ટદેવનું નામ લઈ એમના ચરણમાં આપણે વંદન કરી દેવાના। ઓમ શ્રી ઈષ્ટદેવતાભ્યો નમઃ। આપણા જે કુળદેવતા હોય તથા કુળમાં જે દેવી દેવતાઓ પૂજાતા હોય એમને યાદ કરી એમના ચરણમાં આપણે વંદન કરી દેવાના। ઓમ શ્રી કુળદેવતાભ્યો નમઃ। ગ્રામના દેવતા એવા ભગવાન નાગેશ્વર મહાદેવજીને નમસ્કાર કરી દેવાના। ઓમ શ્રી ગ્રામ દેવતા ભગવાન શ્રી નાગેશ્વર મહાદેવાય નમો નમઃ। આપણે જે સ્થાન ઉપર બિરાજમાન છીએ એવા ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવજીને નમસ્કાર કરી દેવાના। ઓમ શ્રી સ્થાન દેવતા ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવાય નમો નમઃ। ओम श्री वास्तुदेवताभ्यो नमः। ओम श्री लक्ष्मी नारायणाभ्यां नमः। ओम श्री उमा महेश्वराभ्यां नमः। ओम श्री सच्ची पुरुषाभ्यां नमः। ओम श्री वाणी हिरण्यगर्भाभ्यां नमः। अपरा जे माता पिता અને આપણા જે પિતૃ દેવતાઓ છે એમને યાદ કરી એમના ચરણમાં આપણે વંદન કરવાના કે ઓમ શ્રી માતા पितृ चरण कमरेभ्यो नमः। ओम श्री सर्वेभ्यो देवेभ्यो नमः। ओम श्री सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम श्री एतत् कर्म प्रधान देवता भगवान श्री काशी विश्वनाथ महादेवाय नमो नमः। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् मृत्योर्मोक्षेयमामृता संयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षेयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् तमिव बन्धनात् मृत्योर्मोक्षेयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षेयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षेयमामृतात्। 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 ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षेयमामृता। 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 ओम त्र्यंबकं यजामहे
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षे अमामृता
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म मृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्म
जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मम शरणागतम् जन्ममृत्युर्जलाव्याधि पीडितं कर्म बन्धने ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा ब्रह्मा भवन्तु मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च शुक्र शनि राहु केतव सर्वे ग्रहाः शान्तिकरा भवन्तु દૂધનો ત્યાં જગ ભર્યો છે ઈ દૂધનો જગ છે ઈ દૂધનો જગ પેલા બંને ભાઈઓને રોટો ભરી દેવાનો છે અને ધીમે ધીમે તમારે દૂધ દ્વારા અભિષેક કરવાનો છે ઓમ નમઃ શિવાય ઓમ ત્રાંબકાં યજામહે સુગંધિં પુષ્ટિવર્ધનम् ઉર્વારુકમેવ બંધના મૃત્યો
मृत्यो मोक्षेयमामृता त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् मृतमेव बन्धना मृत्यो मोक्षे